छन्दस्य तस्मै श्री गुरुवे नमः। धृतराष्ट्रवाच धर्मक्षेत्रे कुरुक्षेत्रे सामवेतायुयुत्सवः मामका पाण्डवाश्चैव किमकुर्वत सञ्जय कार्पण्यदोषो पहत स्वभाव पृच्छामि त्वां धर्मसम्मूढचेता यश्रेष्यानि चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमात्वां प्रपन्नं। श्रीभगवानुवाच अशोष्यान् अन्वशोचत्वं प्रज्ञावादाञ्च भाससे गतासु वच्च नानुशोचन्ति पण्डिता न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपा न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरं प्राप्ति धीरस्तत्र न मोयति मात्र स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदा आगमापायिनो नित्यास् स्थानस्थितितश्व भारत न जायते म्रियते वा कदाचिन् नायं भूत्वा भवितवा न भूय अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वासासि जीर्णानि यथा विहाय नवानि गृह्णाति नरो पराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिदन्ति शस्त्राणि नैनं दहति पावकः न चैनं कलदन्त्यापो न शोषयति मारुतः जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्मामृतस्य च तस्मात् परिहार्यर्थे न त्वं शोचितुम् अर्हसि देहि नित्यमवध्योऽयम् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुम् अर्हसि नेहाभिक्रमनाशो अस्ति प्रत्यवायो न विद्यते स्वल्पम् अप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिर् एकेह कुरु नन्दना बहुशाखाः हयन्ताश्च बुद्धयो व्यवसायिनां भोगैश्वर्यप्रसन्तानां तयापहत चेतसां व्यवसायात्मिका बुद्धि समाधो न विद्यते त्रैगुणीयो विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्रसस्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजान्तः विषया विनिवर्तन्ते
निराहारस्य देहिनः रसवर्जं रसोपस्य परं दृष्ट्वा निवर्तते ध्यायतो विषया पुंसा सङ्गस्तेषुपजायते सङ्गात् सजायते काम कामात् क्रोधभिजायते क्रोधात् भवति सम्मोहः सम्मोहः स्मृतिविभ्रमः स्मृतिभ्रशान्तबुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तेस्तु विषयानिन्द्रियैश्चरन् आत्मवश्ये विधेयात्मा प्रसादम् अधिगच्छति या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुने यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर अन्नात् भवन्ति भूतानि पर्जन्याद् अन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः यत् यत् आचरति श्रेष्ठस्तत्तत् एवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तत् अनुवर्तते प्रकृते क्रियमाणानि गुणे कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहम् इति मन्यते श्री भगवानुवाच काम एष क्रोध एष रजोगुण सम उद्भवः महाशनो महापाप्मा विधियेनम् इह वैरिणम् श्री भगवानुवाच इमं विवस्वते योगं प्रोक्तवानहं व्ययम् विवस्वान्मनवे प्राह मनो इक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदु सकाले निह महता योगो नष्ट परन्तप यदा यदा हि धर्मस्य ग्लानिर्भवति भारतः अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे हरे कृष्णा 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 हरे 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 राम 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 हरे हरे थैंक यू हरे कृष्णा जोरदार तालियां थैंक यू ऑल ऑफ यू